गणेशपुराणम् उपासनाखण्ड पंचमाध्यायः। भृगुपुत्रस्य वनेन सह समीपगमनम्। ततो मातरमभ्येत्य स्नेहकातरया धिया तां जगाद कथं मातस्त्यजसेन पराधिनम्। पुत्रोवाच सहैव यातो पुत्रोऽयम् इति वाच्यस्त्वया पिता तव वाक्यानुरोधेन यदि मां सह नेष्यति तदा वां सेवनं कुर्यां न मे राज्ये मतिस्तथा। किं तद् राज्यं सुखं तद्यात् भवद्भ्यां रहितस्य मे। सुधर्मोवाच एतावद्धुःखशोकाभ्यां युक्तो राजानमेव च करिष्यति महाबाहो तस्माद् गच्छ ममाज्ञया। पातिव्रत्येन धर्मेण परवत्यस्मि बालक भर्तुरन्यो न देवोऽस्ति योषिता मान्य एव च। सोतोवाच इत्याकर्ण्य नमश्चक्रे मातरं ससुहृत्सुतः प्रदक्षिणीकृत्य ततो नुज्ञां प्राप्य पुरं ययो। अलङ्कृतैर्नागरिकैः पताकाध्वजपल्लवैः सिक्तमार्गं सुगन्धाढ्यं यथेन्द्रनगरं तथा दत्त्वा ताम्बूलवासांसि विसृज्य स्वजनान् नृपः प्रविवेश गृहं श्रीमद्दर्शशोकसमन्वितः। चकार राज्यं धर्मेण सुतवत् पालयन् प्रजाः धर्मार्थकाममोक्षेषु यथा शिक्षं मनोदधे। ऋषय ऊचुः कथं राजा सोमकान्तः किं वनं समुपागतः किं सहायश्च किं चक्रे कर्मणो वद विस्तरात्। सोतोवाच हन्तव कथयिष्यामि सोमकान्तो यथा वनं गत्वा चकार यत्कार्यं सादरं शृणोतानघाः। सुबलज्ञानगम्यामं मात्याभ्यां सुधर्मया धर्मपयायुतोरण्यं प्रविवेश दुरासदम्। अग्रत प्रकृतियातो मध्ये राजाथ पृष्ठतः धर्मपत्नी सुधर्मागात् सीतेव राम पृष्ठतः। एकाशनाश्च चत्वार एकचित्तासनालयाः समदुःखसुखाश्चापि वनाद्वनमुपाययुः। क्षुधातृषाश्रमैर्वापि निम्नोन्नतगताध्वभिः अत्यन्तकर्षितश्चायाम् आश्रित्योपावेशन् क्वचित्। पुनर्वनान्तरं गत्वा ददृशुस्ते सरोमहत् यत्र मातङ्गसदृशा नक्राभान्ति स कच्छपाः। तालास्तमाला सरलाः प्रियाला बकुलाशुभाः सरलापनसजम्बो निम्बाश्वत्थवटादयः। वृक्षाणानालताजालैर्वेष्टिता परितो बभुः। यत्रास्तेतिमीरं गाढं गिरिदर्योदरे यथा यत्र वायो सुखस्पर्शः कुमुदोत्पलगन्धवान् यस्मान्नयन्ति मुनयो विशासन च फलानि च
यत्र हंसा बकाश्येनाः सुखाकाकाश्च कोकिलाः सारिकाश्चक्रवाकाश्च नानारावान् विकुर्वते न यत्र शीतोष्णकरांशुसन्धि नानालतापुष्पकुजाश्रितानां शत्रुर्भयं यत्र न चैव मृत्युः स्वर्गे यथा पुण्यवतां द्विजेन्द्राः तत्र गत्वा जलं सर्वे वपुःशीतं श्रमापहं स्नात्वा नित्यक्रियां कृत्वा फलानि भुभुजुश्चते सुष्वापचक्षणं राजा कच्चे कोमलवालुके धर्मपत्नी सुधर्मा च पादसंवाहने स्थिता तस्यानुमतमाज्ञाय द्वावमात्यावगच्छताम् आद्रतुं कन्दमूलानि फलानि च विसानि च ददर्श तत्राद्भुतरूपमुग्रम् बालं सुधर्मा प्रभया ज्वलन्तम् उत्कृष्टरूपस्य कृते स्मरन्तं जातं पुरा बालमिति स्म मेने दृष्ट्वैव सोतं जहृषे सुधर्मा मेने च तं साहित्यकारिणं च क्षुब्धं प्रसन्नं हृदयं समीक्ष्य अकारिणं चोपकरं हि वक्ति पप्रच्छ तं कश्च कुतश्च यातः कस्यासि पुत्रो जननी च काते वदस्व शब्दामृत धारयामे सखेव कर्णो परतोषयाशो सोतवाच इति स्म पृष्टः स जगादबाल तां राजपुत्रीं सुधया गिरा मे पिता भृगुर्भामिनी मे पुलोमा माता जलार्थे स्वगृहादिहागाम् च्यवन खलो नाम्नाहं पितुराज्ञाकरशुभे त्वं च काकतमोयन्ते कथं वनमिदं गतः स्रवन्ति कथमङ्गानि वर्षाकाले गिरेरिव अति दुर्गन्धता चास्य केन वा वद कर्मणा क्रमीभार समाकीर्णममुं वासे वसे कथं स्वयं चारुतरा भूत्वा सुकुमारी सुलोचना चारु प्रसन्नवदना चारु सर्वाङ्गशोभिनी कच्चित् पूर्वं न पित्रा ते सुहृद्भिर्भ्रातृभिर्द्विजैः विज्ञातोऽयं वरकुष्टे कृमिभाराकुलोऽपि च कथमेनं मृतवती दुर्गमं चागतावनम् सोतवाच इति पृष्टा सुधर्मा सा मुनिपुत्रेण धीमता व्याचष्टे सकलं तस्मै शोकहर्षसमन्विता सुधर्मोवाच सौराष्ट्रदेशे विख्यातं देवताख्यं पुरं महत् तत्रायं सोमकान्तो मे भर्ता राज्यं चकारः अतिमानी वदान्यश्च शूरो दृढपराक्रमः असंख्यातबलोपेतो रिपुराष्ट्रविमर्दनः यज्वाति सुन्दरश्रीमान् सुहृदानन्दकारकः विवेक्तासक्तधर्मो
तर्ककार्याणां विवेक्ता सर्वकार्याणां नीतिशास्त्रविशारदः राज्यं स्वं बुभुजे राजा बहुकालं द्विजोत्तम इमामवस्थां सम्प्राप्तः पूर्वकर्म विपाकतः अमात्यद्वय संयुक्तो वनमेतत् समागतः भ्रमन्ति पृष्ठलग्नास्य पुत्रे राज्यं प्रयच्छतः सुबालज्ञानगम्याभ्यां प्रकृतिभ्यामिहागत राज्ञोऽनुज्ञां समादाय फलार्थं तौ वने गतो इहास्मान् राक्षसा प्रेता भूतानि मृगपक्षिणः नानाविधा भीषयन्ते कथं न भक्षयन्ति न जाने दुःखभोगाय स्थापयन्त्यग्रतोऽपि च दुःखस्यान्तं न पश्यामि कर्मणो दुष्कृतस्य च कटुत्तेक्ताम्ललवणं मधुरस्निग्धभोजने न तथा रुचिरस्याभूत् परितस्य द्विजातिभिः यथेदानीं कन्दमूलकषायाम्लफलादिषु दरिद्राणामाहारः पाकोऽपि भक्षितस्य च न तथा श्रीमतां शक्ति रशने पाक एव च यस्येते कोमले दिव्ये शयने स्म मनोरमे इदानीं यत्र कुत्रापि पश्यकालविपर्ययं यस्य दिग्व्यापिनश्चासन् नानापरिमलाशुभाः य आनन्दमये सिन्धो मग्नोऽभूत् पण्डितैर्वृतः पूयशोणितदिग्धस्य पूतिगन्धोऽपि साम्प्रतम् स इदानीं दुःखमये कृमिभिः परिवारितः कथन्तरेम दुःखाब्धिं न जाने भृगोनन्दन भवपोत्त इवागाधे मज्जन्तं नौरिवार्णवे भवपोत्त इवागाधे मज्जन्तं नौरिवार्णवे इति श्रीगणेशपुराणे उपासनाखण्डे सुधर्माच्य वनसंवादो नाम 5मोऽध्यायः।